नमः। ॐ शीघ्रसिद्धिदायै नमः। ॐ साधुसेव्यायै नमः। ॐ साधुगम्यायै नमः। ॐ साधुसन्तुष्टमानसायै नमः। ॐ खट्वाङ्गधारिण्यै नमः। ॐ खर्वायै नमः। ॐ खड्गखर्परधारिण्यै नमः। ॐ षड्वर्गभावरहितायै नमः। ॐ षड्वर्गपरिचारिकायै नमः। ॐ षड्वर्गायै नमः। ॐ षडङ्गायै नमः। ॐ षोढायै नमः। ॐ षोडशवार्षिक्यै नमः। ॐ क्रतुरूपायै नमः। ॐ क्रतुमत्यै नमः। ॐ ऋभुक्षक्रतुमण्डितायै नमः। ॐ कवर्गादिपवर्गान्तायै नमः। ॐ अन्तस्थायै नमः। ॐ अनन्तरूपिण्यै नमः। ॐ अकाराकाररहितायै नमः। ॐ कालमृत्युजरापहायै नमः। ॐ तन्व्यै नमः। ॐ तत्त्वेश्वर्यै नमः। ॐ महातत्त्वायै नमः। ॐ तारायै नमः। ॐ त्रिवर्षायै नमः। ॐ ज्ञानरूपिण्यै नमः। ॐ काल्यै नमः। ॐ कराल्यै नमः। ॐ कामेश्यै नमः। ॐ छाया अम्बे अम्बिकेऽम्बालिके नमानयति कश्चन ससस्त्यश्वकः सुभद्रिकाङ्कां पीलवासिनीं श्रीश्च ते लक्ष्मीश्च पत्न्या अहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्नेषाणामं मा ईशान सर्वलोकं मा ईशाना पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टु धिया वासुः। चोदयित्री सूनृतानां चेतन्ति सुमतीनां यज्ञं दधे सरस्वती महो अर्णः सरस्वती प्रचेदयति केतुना धियो विश्वा विराजति। श्रीदुर्गालक्ष्मी सरस्वती स्वरूपिण्यै श्रीललितापरमेश्वर्यै नमः। सर्वापराधक्षमापनार्थं सर्वमङ्गलावाप्त्यर्थं कर्पूरनीराजनं सन्दर्शयामि। आचमनीयं समर्पयामि। रक्ष रक्षां धारयामि। श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु।